श्रोता बंधु आम पाठ करुचे श्रीमद् भगवद गीतार प्रथम अध्याय। आज आम संपूर्ण अध्याय को अभ्यास करिबा। आपण माने जदि प्रत्येक श्लोकर अभ्यास एवं व्याख्या जानिबा पई चाहंती दयाकरी मोर चैनल को विजिट करंतु। आसंतु आरंभ करिबा प्रथम अध्याय। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता जुजुत्सवः मामकः पाण्डवाश्चैव किमकुर्वत संजयः। संजय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजवचनम् अब्रवीत् पश्यैतं पाण्डुपुत्राणाम् आचार्य महतीं च मम व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्च केतानः काशीराजश्च वीर्यवान् पुरुजित कुंती भोजश्च शैव्यश्च नरपुंगवः युधामन्युश्च विक्रांत उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टाजे तन्निबोध द्विजोत्तम नायक मम सैन्यस्य संज्ञार्थं तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहारणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् आयानेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जन्नयन हर्षं गुरुवृद्धः पितामहः सिंहनादं विनद्वेच्चैः शंखं दध्मौ प्रतापवान् ततः शंखाश्च भैर्यश्च पणबाणक गोमुखाः सहस्यैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेते अर्हैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतु पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मा भृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पको कस्यश्च परमेश्वासः
शिखंडी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वसः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मो पृथक् पृथक् सघोषधर्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमूलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रभृते शस्त्रसंपाते धनुरुद्यम्य पाण्डवाः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेता निरीक्षेऽहम् युद्धुकामानवस्थितान् कैर्मेया सह युद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्षेऽहम् य एतत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितां उवाच पार्थ पश्यैतान् समवेतान् कुरुनीति तत्र पश्यत् स्थितान् पार्थः पितृनाथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परया बिष्टो विसिदन्निदमम्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सिदन्ति मम गात्राणि मुखं च परिशुष्यति बेपथुश्च शरीरे मे रोमहर्षश्च जायते गण्डिवं स्रंसते हस्तात् त्वक् चैव परिदह्यते न च स्वप्नम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न कङ्खे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोर्गै जीवितेन वा ये समर्थे कांक्षितं नो राज्यं भोगः सुखानि च त इमेव स्थिता युद्धे प्राणंस्त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुलः स्वसुरः पुत्राः श्यालः सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि
घ्नतोपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतुः किं नो महि कृते निहत्य धार्तराष्ट्रान्नाः का प्रीतिः स्यार्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मर्णाः भयं हन्तु धारतराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यप्येतेन पश्यन्ति लोभपहता चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न गेयम् अस्माभिः पापदस्मन्निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यर्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृत्स्न प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसंकरः संकरो नरकायेव कुलघ्नानं कुलस्य च पतन्ति पितरो हेसं लुप्तपिण्डोदकक्रियः दोषैरेत्यै कुलघ्नानं वर्णसंकरकारकैः उत्सद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणं मनुष्याणं जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बाता महत्पापं कर्तुं व्यवसिता भयं यद्रज्यसुखलोभेन हन्त्वं स्वजनमुद्यताः यदि माम प्रतीकारं अशस्त्रं शस्त्रपाणयाः धार्तराष्ट्रारणे हन्योः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशात् विसृज्य ससरं चापं शोकसंविघ्नमानसाः ॐ तत्सत् इति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगे नाम प्रथमोऽध्यायः। धन्यवाद। राधे राधे।